नमस्ते प्रिय प्रेक्षकाः। अत्र सारावल्याः समुद्रतः चतुर्ग्रहयोगः एव अत्र वयं चर्चां कुर्मः। योगेऽस्मिन् जातः नरः कीदृशः भवति इति कल्याणवर्मा सविशदं विशदीकरोति श्लोकेऽस्मिन्। भवन्तः श्लोकं पठन्तु प्रथमतः। परदारगमनशीलो विशीलभार्यो विपन्नबन्धुश्च प्राज्ञो लोकद्युष्टः स्यादिन्दुबुधार्गी भृगुपुत्रैः। अत्र श्लोकेऽस्मिन् जातः जनः कीदृशः भवति? अत्र कल्याणवर्मा वदति सः नरः परदारगमनशीलः भवति। परस्य दारासु गमनं शीलं यस्य सः परदारगमनशीलः। परस्य दारासु सः अन्यपुरुषस्त्रीणां विषये आसक्तः भवति। स्त्रीविषयस्य आसक्तिः वर्तते। अत्र अन्यपुरुषस्य स्त्रीविषये सः आसक्तः वर्तते। पुनः सः विशीलभार्यायाः पतिः भवति। विगताशीला भार्या यस्य सः विशीलभार्यः। दुशीलयुक्तायाः भार्यायाः पतिः भवति सः। पुनः सः नरः विपन्नबन्धुः च भवति। विपन्नः बन्धुः यस्य सः विपन्नबन्धुः सः बन्धुविहीनः भवतीत्यर्थः। पुनः सः प्राज्ञः भवति, सः पण्डितः भवति, अस्य प्रज्ञाविशेषः अस्ति, सः विद्वान् भवति। पुनः सः लोकद्युष्टः भवति, सः लोकैः दुष्टः भवति, सः जनैः द्वेष्टः भवति इत्यर्थः। अत्र चतुर्ग्रहाणां योगे त्रीणां शुभग्रहाणां एकस्य पापग्रहस्य योगे जातस्य नरस्य अवस्था समीचीना न भवति, कष्टतमा एव भवति इत्यर्थः। सुयोगः न भवति एषः योगः। धन्यवादः।